प्रजापतिश्चरति गर्भे हन्तः यस्मिन् निवगम् सञ्चविचैति सर्वम् यस्मिन् देवा अधिविश्वे निषेदुः तदेव भूते परमे प्रजाः ततः प्रसूता जगतः प्रसूतितो येन जीवान् सद्यभूम्या यदोषधीभिः पुरुषापगम् हि परात्परम् यन्महतो महान्तम् एतैकमव्यक्तमनन्तरूपम् विश्वम् पुराणम् तमसः परस्तात् तदे वर्तनम् ददु सत्यमाहुस्तदेव ब्रह्म परमम् कवीनाम् अवश्यम् पुरुषम् जगतु अभिभ्रदग्न आकहि श्रियामापरिपादय पुरुषस्य विद्मनसहस्राक्षस्य च विद्महे हिरण्यगर्भाय धीमहि विष्णुमुखा वै देवाश्चन्द्रोभिरिमान् लोकादनपजय्यमभ्यजयन् महागुम्यन्द्रो वज्रबाहुषोडशी जन्म यच्छतु स्वस्तिनो मघवा करोतु हन्तु पात्मानम् योगम् यौषिणम् शरीरम् यज्ञबलम् दिःशान्तिः हरिः ॐ परिश्चितः गुरुब्रह्म गुरुविष्णु गुरुदेव महेश्वरः गुरुसाक्षात् परं ब्रह्मस्मै श्रीगुरवे नमः सहना भवतु सहनौ भवतु सह वीर्यं करवावहै
ఎన్నో తెలుస్తుంది.